ॐ आञ्जनेयाय नमो महाबलाय नमो वायुपुत्राय नमः सूर्यमित्राय नमो वज्रदेहाय नमः सत्त्वबाहवे नमः ओ नमो रामदूताय नमः सीता सन्नुताय नमो मेरुधीराय नमः स्वयं वीराय नमः सुग्रीवप्रियकराय नमः सर्वप्राणधराय नमः प्रदायकाय नमः शरीर शरीरपुष्टि प्रवर्धकाय मनस्तुष्टि संपोषकाय नमः शक्ति नमः ओम भक्त सुलभाय नमस्ते जो वल्लभाय सचिवाय नमः परा भक्ति सूत्राय नमो लक्ष्मणप्राणप्रदात्रे नमः सर्वजीव भविष्यद्विधात्रे नमः